तेनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सोचकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिभ्यः पतञ्जलिभ्यः शुद्धविद्यासम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो मयेभ्यो गुरुभ्यः। ह्यः अनुर्लक्षणे पर्यन्तम् अधीतम्। अनेन कर्मप्रवचनीयसंज्ञा भवति। तेन गतिसंज्ञा उपसर्गसंज्ञा एते उभेपि न भवतः इति ज्ञातम्। अनन्तरं कर्मप्रवचनीयसंज्ञायां सत्याम् इदमेकं प्रयोजनम् उक्तं, किं तत् गतिसंज्ञा वा उपसर्गसंज्ञा वा न भवति। तेन किं भवति? गतिसंज्ञान्निमित्तीकृत्य यानि कार्याणि, उपसर्गसंज्ञान्निमित्तीकृत्य यानि कार्याणि तानि न प्रवर्तन्ते इति स्पष्टम्। तावदेव प्रयोजनं वा? तावद्यदि प्रयोजनं तर्हि अत्र द्वितीयाविभक्तिविधायके प्रसङ्गे किमर्थं कर्मप्रवचनीयानां निवेशः? अतः अग्रे दर्शयति कर्मप्रवचनीययुक्ते द्वितीया। अयं मुख्यः विषयः। कर्मप्रवचनीयसंज्ञा अस्ति चेत् द्वितीया विभक्तिर्भवति इति विधानमेव अत्र मुख्यम्। कर्मसंज्ञा कर्मप्रवचनीयसंज्ञा एतयोः उभयोः भेदः वर्तते महान्। उभयोः अपि कदाचित् संशयवशात् भ्रान्तिर्न स्यात्। कर्मप्रवचनीय इति एतेषाम् अनु, प्रति, परि, अधि, उप एतेषां सर्वेषामपि कर्मप्रवचनीय इति नामधेयं वर्तते। एतेषाम् अनु इत्यादीनां सर्वेषामपि कर्मप्रवचनीय इति नामधेयमस्ति। तेषां योगः अथवा तैः योगः यदा भवति, येषां तैः योगः भवति, तस्मात् तेभ्यः द्वितीया विभक्तिर्भवति इति अत्र विषयः। कर्मसंज्ञा तु यस्य कर्मसंज्ञा वर्तते तत्र द्वितीया विभक्तिर्भवति इति तत्र विषयः। उभयोः महान् भेदः अस्ति। कर्म कर्मप्रवचनीय इति उभयत्र कर्म इति दृश्यते इति कृत्वा उभयोः समानत्वं न चिन्त्यम्। कर्म इति अत्र विद्यमानः शब्दः क्रियावाचकः इति पूर्वं पठितवन्तः। भवतु कर्मप्रवचनीययुक्ते द्वितीया। एतेन योगे द्वितीया स्यात्। एतेन योगे अर्थात् कर्मप्रवचनीयेन योगे द्वितीया स्यात्, द्वितीया विभक्तिः भवति इत्यर्थः। पर्जन्यो जपमनुप्रावर्षत् हेतुभूतजपोपलक्षितं वर्षणम् इत्यर्थः। परापि हेतौ तृतीया अनेन बाध्यते लक्षणेत्थं भूत इत्यादिना सिद्धे पुनः संज्ञाविधानसामर्थ्यात्। पर्जन्यः जपमनुप्रावर्षत् इदमुदाहरणम् अनुर्लक्षणे इति सूत्रस्यापि कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रस्यापि। यतोहि अत्र अनुर्लक्षणे इति सूत्रस्य उदाहरणं कथं भवति नाम, अणु इत्यस्य कर्मप्रवचनीय इति नामधेयं भवति, तस्य उदाहरणं पर्जन्यः जपमनुप्रावर्षत्। कर्मप्रवचनीययुक्ते द्वितीया अस्य उदाहरणमपि इदमेव। कुत्र? जप इति शब्दात् द्वितीया विभक्तिः अनु इति कर्मप्रवचनीयेन योगे इति अस्य उदाहरणम्। एतस्य विवरणं वदति हेतुभूतजपोपलक्षितं वर्षणम् इत्यर्थः। वृष्टौ हेतुः जपः एव। वृष्टि आरम्भे लक्षणं जपश्रवणम् अथवा जपारम्भः। अतः नाम कदा वृष्टिरभूत् इति वृष्टेः आरम्भकालस्य आकाङ्क्षायां समाधानं यथा जपः आरब्धः इति, अथवा जपः यदा श्रुतः एवं सः तत्र वृष्टेः आरम्भे चिह्नत्वेन उक्तः। तथैव वृष्टिपाते वृष्टि आरम्भे कारणं किम्
जपारम्भः जपश्रवणम् इति कारणम्। अतः एकस्यामेव वर्षणक्रियायां हेतुः वर्तते जपारम्भः, लक्षणमपि अस्ति जपारम्भः इति हेतुभूतं लक्षणमिदम्। अतः अनुर्लक्षणे इति सूत्रेण अनु इति शब्दस्य कर्मप्रवचनीयमिति नामधेयं, कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेण द्वितीया विभक्तिश्च कृता, तेन जपमनुप्रावर्षत् इति निष्पन्नम्। परापि हेतौ तृतीया अनेन बाध्यते। परापि हेतौ तृतीया, अत्र कारणं वर्तते जपः इति खलु अधीतं। यदि कारणमस्ति हेतौ इति सूत्रेण तृतीया विभक्तिर् स्यात्, परन्तु अत्र तृतीया विभक्तिः न दृश्यते। कथम् इति प्रश्नः। समाधानं वदति परापि हेतौ तृतीया अनेन बाध्यते। किमर्थं? लक्षणेत्थं भूत इत्यादिना सिद्धे पुनः संज्ञाविधानसामर्थ्यात्। लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रमेकम् अग्रे आगमिष्यति इति पठितं। तेनैव सूत्रेण अणु इत्यस्य कर्मप्रवचनीयसंज्ञायां सिद्धायां पुनः अत्र अनुर्लक्षणे इति सूत्रेण अनु इति शब्दस्य कर्मप्रवचनीयसंज्ञां विदधाति। तेन सिद्धापि कर्मप्रवचनीयसंज्ञा पुनः विधीयते। अतः हेत्वर्थे लक्षणे अनु इत्यस्य कर्मप्रवचनीयसंज्ञा एव, तदा द्वितीया विभक्तिरेव इत्यर्थः। एतस्य विवरणं बालमनोरमायां पश्यामः। कर्मप्रवचनीय युक्ते इति भावेक्तः तदाह एतेन योगे पर्जन्यः जपमनु इति। कदा पर्जन्यः अवर्षदिति प्रश्ने उत्तरमिदम्। अत्र वृष्टिकालः उपदेश्यः। स च दुर्ज्ञानत्वात् शाखाग्रं प्रति द्विकलश्चन्द्रः इतिवत् प्रज्ञानं किञ्चिद् अवलम्ब्यैव ज्ञाप्यः। जपः अत्र प्रज्ञानं, तत्र जपकाले पर्जन्यः प्रावर्षदिति सम्भवति। हेतुभूतः जपः हि अत्र लक्षणं, हेतुत्वं च पूर्वकालवृत्तित्वघटितम्। एवं च वर्षहेतुभूत वरुणजपोत्तरकाले पर्जन्यः प्रावर्षत् इति उत्तरं पर्यवस्यति। कर्मप्रवचनीययुक्ते द्वितीया, तस्य महती व्याख्या कापि नास्ति। पर्जन्यः जपमनुप्रावर्षत् एतस्य वाक्यस्य विवरणमस्ति अत्र। कदा पर्जन्यः अवर्षत् इति प्रश्नः उक्तं खलु पूर्वं। कदा पर्जन्यः अवर्षत् इति प्रश्ने इदम् उत्तरं किं? पर्जन्यः जपमनुप्रावर्षत् इति उत्तरम्। अत्र वृष्टिकालः उपदेश्यः। वृष्टिः कदा अभूत् इति वक्तव्यं, तदा इदम् उक्तं। स च दुर्ज्ञानत्वात् वृष्टिकालः ज्ञातुम् अशक्यः। अतः किं वदति? शाखाग्रं प्रति द्विकलश्चन्द्रः इतिवत् प्रज्ञानं किञ्चित् अवलम्ब्यैव ज्ञाप्यः। चन्द्रः कुत्र अस्ति इति चेत् शाखाग्रं प्रति द्विकलश्चन्द्रः इति प्रयोगः। चन्द्रस्य स्थानं किम् आकाशे इति वक्तव्यं चेत् वयं तद् वक्तुं निश्चयेन वक्तुं न शक्नुमः। अतः किञ्चित् तत्र लक्षणं वदन्ति। शाखाग्रे, शाखाग्रे नाम शाखायाः अन्तिमे भागे अस्ति चन्द्रः। वस्तुतः शाखायाः अन्ते अस्ति वा अयं? न। अग्रे नाम आरम्भः, वृक्षस्य शिखरभागः, तत्र अस्ति वा चन्द्रः? न खलु। परन्तु वयं तथा किमर्थं वदेम? शाखायाः अग्रभागः यस्यां दिशि तस्यामेव दिशि चन्द्रः अपि अस्ति इति चन्द्रस्य दिशि ज्ञापनाय शाखायाः अग्रभागः लक्षणत्वेन, प्रज्ञानत्वेन, चिह्नत्वेन उपयुक्तः। शाखाग्रं प्रति द्विकलश्चन्द्रः इतिवत्
प्रज्ञानं किञ्चित् अवलम्ब्यैव ज्ञाप्यः। प्रज्ञानं किञ्चित् नाम किञ्चित् तत्र चिह्नम् अवलम्ब्यैव एषः ज्ञाप्यः। कः? वृष्टिकालः ज्ञाप्यः। किम् अवलम्ब्य? जपारम्भकालम् अवलम्ब्य। अतः जपः अत्र प्रज्ञानं। तत्र जपकाले पर्जन्यः प्रावर्षदिति सम्भवति। जपकाले जपारम्भकालः यः तस्मिन् काले पर्जन्यः प्रावर्षत् इति सम्भवति। हेतुभूतजपः हि अत्र लक्षणम्। जपस्य लक्षणं किं वर्तते? जपस्य लक्षणं क्षन्तव्य। वृष्टेः लक्षणं जपः। सः वृष्टौ हेतुभूतः अपि। हेतुत्वं नाम किम् इति वदति? पूर्वकालवृत्तित्वघटितं। पूर्वकालवृत्तित्वघटितं नाम जपः अपि वर्तते, वृष्टिरपि अस्ति। उभयोर्मध्ये किं पूर्वं प्रवर्तते? जपो वा वृष्टिर्वा? जपः प्रवर्तते अथवा वृष्टिः? जपः। अतः सः हेतुः। नाम हेतुः पूर्वं प्रवर्तते, अनन्तरं कार्यं प्रवर्तते। कारणमादौ अनन्तरं कार्यम् इति कश्चन सम्बन्धः। कारणम् आदौ भवति, अनन्तरं कार्यं भवति। एषः वस्तुतः सामान्यः। परन्तु कदाचित् अलङ्कारादिषु कार्यम् आदौ कारणम् अनन्तरम् इत्यपि दर्शयन्ति। सः कश्चन अलङ्कारः इति उच्यते। भवतु। परन्तु सामान्यतया किं भवति? हेतुः आदौ प्रवर्तते, आदौ भवति, अनन्तरं कार्यं भवति। अतः जपः अत्र हेतुः, सः पूर्वं प्रवृत्तः, अनन्तरं वृष्टिः आरब्धा इति जपस्य वृष्टौ हेतुत्वम्। एवं च वर्षहेतुभूत वरुणजपोत्तरकाले कस्य जपः? वरुणस्य जपः। वरुणजपोत्तरकाले कः अभूत्? वर्षः, वृष्टिरभूत्। पर्जन्यः प्रावर्षदिति उत्तरं पर्यवस्यति। तत्र लक्षणं हेतुत्वं च इति द्वयं तृतीयार्थः। तदुभयम् अनुना द्योत्यते। अत्र तृतीयार्थः तृतीयार्थः इति दोषाय भवेत्। तदुभयम् अनुना द्योत्यते। क्षणमेकं। बालमनोरमा कर्मप्रवचनीययुक्ते द्वितीय। द्वितीयार्थः। सः अत्र दोषः वर्तते PDF मध्ये। वस्तुतः अत्र किं भवेत्? द्वितीयार्थः इति भवेत्। लक्षणत्वं हेतुत्वं च इति द्वयं द्वितीयार्थः। यतोहि जपमनुप्रावर्षदिति जपम् इति द्वितीया विभक्तिर्वर्तते। अतः द्वितीया विभक्तेः अर्थः वर्तते लक्षणत्वं हेतुत्वं च इति। अत्रैव दोषः अस्ति। तदुभयम् अनुना द्योत्यते। इदं लक्षणत्वं हेतुत्वम् उभयमपि अनुना, अनु इति शब्देन द्योत्यते। लक्षणत्वं च ज्ञानजनकज्ञानविषयत्वं। जपज्ञानेन तदुत्तरकालविशिष्टा वृष्टिर्ज्ञाप्यते। लक्षणत्वं नाम किम् इति चेत् ज्ञानजनकज्ञानविषयत्वम्। एकस्य ज्ञानेन अन्यस्य ज्ञानस्य निष्पत्तिः, तद्विषयत्वमेव लक्षणत्वम्। अत्र कथं? जपज्ञानेन वृष्टि आरम्भकालज्ञान विषयत्वं वर्तते। अर्थात् जपारम्भकालज्ञानं यदस्ति तेन ज्ञानेन वृष्ट्यारम्भकालस्य ज्ञानं निष्पन्नम् इति लक्षणत्वम् अत्र वर्तते। ततश्च जपात्मकहेतुज्ञानजन्यज्ञानविषयः वर्षणम्। अतः हेतुत्वं लक्षणत्वम् उभयमपि दर्शयति। अत्र
जपात्मकहेतुज्ञानजन्य ज्ञानविषयः जपभूतहेतुः यः तस्य ज्ञानेन यज्जन्यं यन्निष्पन्नं वर्षणं तज्ज्ञानविषयः बोधः इति एवं हेतुभूता इति अनभिहिताधिकारात् न पर्जन्या द्वितीया तस्य तिङ् अभिहितत्वात् पर्जन्यः जपमनुप्रावर्षत् इति अस्ति खलु पर्जन्यः जपम् अनुप्रावर्षत् अत्रापि अन्यः दोषः वर्तते पुनः अनभिहिताधिकारात् न पर्जन्यात् द्वितीया इति अस्ति खलु वस्तुतः तत्र तृतीया इति भवेत् द्वयं तृतीयार्थः इति यदा आसीत् तत्र द्वितीयार्थः इति भवेत् इतस्ततः अभूत् उभयं भवतु हेतुभूता इति अनभिहिताधिकारात् न पर्जन्यात् तृतीया इति भवेत् वस्तुतः वाक्यं किं वदति पर्जन्य इति शब्दात् पर्जन्यः प्रावर्षत् इति वाक्यं पर्जन्यः प्रावर्षत् प्रावर्षत् इति कर्तरि अस्ति अतः कर्ता वर्तते पर्जन्यः अनभिहिते कर्तरि तृतीया स्यात् परन्तु प्रावर्षत् इति तत्र विद्यमानेन तिङा कर्तुः अभिधानात् अनभिहिते कर्तरि एव तृतीया अभिहिते कर्तरि तु प्रथमा एव भवति अतः अभिहितकर्ता पर्जन्य इति तस्मात् अभिहिते कर्तरि प्रथमा विभक्तिः कृता अवगतं खलु पर्जन्यः प्रावर्षदिति वाक्ये प्रावर्षदिति तिङा कर्तुः अभिधानात् कर्तृसंज्ञकः यः पर्जन्य इति शब्दः तस्मात् प्रथमा एव न तु तृतीया तस्य तिङा अभिहितत्वात् कस्य कर्तुः तिङा प्रावर्षद् इत्यत्र विद्यमानेन तिङा अभिहितत्वात् अभिधानात् उक्तत्वात् ननु हेतुत्वांशस्य कथमिह लाभः अनुर्लक्षणे इत्यत्र तदनुपादानात् एवं च हेतुत्वाविवक्षायां वृक्षमनुविद्योतते विद्युत् इत्यत्र अनुर्लक्षणे इति सावकाशम् हेतौ इति तृतीया तु धनेन कुलम् इत्यादौ सावकाशा पर्जन्यः जपमनुप्रावर्षदित्यत्र तु तदुभयमपि प्रसक्तं तत्र परत्वात् हेतुतृतीया एव स्यात् इत्यत आह परापि इति किं वदति हेतुत्व अविवक्षायां वृक्षमनुविद्योतते विद्युत् हेतुत्वांशस्य कथमिह लाभः अनुर्लक्षणे इत्यत्र तदनुपादानात् कश्चन प्रश्नः कः अनुर्लक्षणे इति सूत्रेण लक्षणे अर्थे विवक्षिते अथवा द्योत्ये अनु इत्यस्य कर्मप्रवचनीयसंज्ञा स्यात् इत्येतावान् अर्थः स्यात् हेतु इति अर्थः सूत्रेणोक्तश्चेत् कथं हेत्वर्थः अत्र व्याख्यायाम् उच्यते इति प्रश्नः समाधानत्वेन विचारमेकं प्रदर्शयति हेतौ इति तृतीया तु किम् एवं च हेतुत्वविवक्षायां वृक्षमनुविद्योतते विद्युत् इत्यत्र अनुर्लक्षणे इति सावकाशम् हेतुत्वाविवक्षायां क्षणमेकम् अत्रापि अनुर्लक्षणे इति सावकाशम् वृक्षमनुविद्योतते विद्युत् वृक्षम् अनुविद्योतते विद्युत् इदम् एकं वाक्यम् अत्र अनु इति यदस्ति तत् लक्षणार्थे विद्यमानं लक्षणार्थद्योतकम् इदम् अनु इति अतः कर्मप्रवचनीयसंज्ञा केन अनुर्लक्षणे इति सूत्रेण कर्मप्रवचनीयसंज्ञा अस्ति चेत् कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेण द्वितीया विभक्तिर्भवति एवं च हेतुत्वाविवक्षायां वृक्षम् अनुविद्योतते विद्युत्
विद्युत् कुत्र विद्योतते वृक्षम् अनु इति समाधानं तत्र अनु इति लक्षणे अर्थे विद्यमानम् अतः कर्मप्रवचनीयसंज्ञा कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिः हेतौ इति तृतीया तु धनेन कुलम् इत्यादौ सावकाशा हेत्वर्थे तृतीयायाः विधानं कुत्र वर्तते धनेन कुलं दण्डेन घटः पुण्येन दृष्टो हरिः इत्यादिषु केवलं हेतुभूतेषु हेतौ इति सूत्रेण तृतीया सावकाश पर्जन्यः जपमनुप्रावर्षदित्यत्र तु तदुभयमपि प्रसक्तम् पर्जन्यः जपमनुप्रावर्षत् इति किञ्चित् वाक्यम् अस्मिन् वाक्ये अनु इति यदस्ति तद् हेतुभूतमपि वर्तते लक्षणमपि अस्ति अतः तस्य हेतौ तृतीयापि प्राप्ता अनु इत्यस्य कर्मप्रवचनीयसंज्ञा अस्ति इति कारणेन द्वितीयापि प्राप्ता तत्र परत्वात् हेतुतृतीया एव स्यात् उभयोर्मध्ये हेतौ इति सूत्रेण विधीयमाना तृतीया एव परा वर्तते अतः हेतुतृतीया एव प्राप्ता अतः आह परापि इति मूले अस्ति खलु परापि हेतुतृतीया पुनः विधानात् अनुर्लक्षणे इति पुनः कर्मप्रवचनीयसंज्ञाविधानात् बाधते इति तद्वदति अनुर्लक्षणे इति कर्मप्रवचनीयत्वप्रयुक्तद्वितीया विधान इत्यर्थः अनुर्लक्षणे अनेन सूत्रेण तु कर्मप्रवचनीयसंज्ञा एव विधीयते न तु द्वितीया परन्तु कर्मप्रवचनीयसंज्ञा अस्ति चेत् द्वितीया एव खलु भवति अतः किं वदति कर्मप्रवचनीयत्वप्रयुक्तद्वितीया विधान अनुर्लक्षणे इति सूत्रारम्भमेव अत्र हेतौ इति तृतीयां बाधते इति वदति हेतौ तृतीया परापि अनेन बाध्यते नाम कर्मप्रवचनीययुक्ते द्वितीया बोधनार्थं यत् प्रेरयति अनुर्लक्षणे इति सूत्रेण कर्मप्रवचनीयसंज्ञा विधानं तदत्र बाधते तद् बाधते कं हेतौ प्राप्तां तृतीयां बाधते इति पुनः विज्ञानात् वृक्षमनुविद्योतते विद्युत् इत्यत्र हि अनुर्लक्षणे इत्यस्य न प्रयोजनं लक्षणेत्तमित्येव सिद्धेः वृक्षमनुविद्योतते विद्युत् इति वाक्ये अनु इत्यस्य कर्मप्रवचनीयसंज्ञाविधानार्थम् अनुर्लक्षणे इति सूत्रम् अपेक्षते इति न च वाच्यं कुतः अनुर्लक्षणे इत्यपेक्षया लक्षणेत्तं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेणैव अनु इत्यस्य कर्मप्रवचनीयसंज्ञा सिद्धा कुत्र वृक्षमनुविद्योतते विद्युत् इति केवलं लक्षणार्थः यत्र विवक्षितः तत्र अतः तदर्थम् अनुर्लक्षणे इति नापेक्षते ततश्च अनुर्लक्षणे इत्यारम्भसामर्थ्यात् तथापि पुनः अनुर्लक्षणे इति सूत्रम् आरब्धम् अतः आरम्भसामर्थ्यात् हेतुभूते लक्षणे अनोः कर्मप्रवचनीयत्वलब्धया द्वितीयया हेतौ तृतीया बाध्यते इति विज्ञायते इत्यर्थः ततश्च तथापि पुनः अनुर्लक्षणे इत्यारम्भसामर्थ्यात् लक्षणेत्तं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेणैव अनु इत्यस्य कर्मप्रवचनीयसंज्ञायां कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेण द्वितीया विभक्तौ प्राप्तायां सत्यां पुनः अनुर्लक्षणे इति सूत्रम् आरब्धं तेन हेतुभूते लक्षणे अनोः कर्मप्रवचनीयसंज्ञा भवति तेन द्वितीया प्राप्ता सा द्वितीया हेतौ या तृतीया प्राप्ता तां तृतीयां बाधते इति विज्ञायते ततश्च हेतुत्वमपि शाब्दबोधे विषयः इति फलति तेन अनुर्लक्षणे इति सूत्रस्य उपदेशावस्थायां यद्यपि हेतु इति शब्दः नोक्तः तथापि शाब्दबोधे पर्जन्यः जपमनुप्रावर्षत् इति वाक्यस्य अर्थावबोधे हेतुत्वमपि प्रविशति इति अर्थः फलति तेन पर्जन्यः जपमनुप्रावर्षत् इति वाक्यार्थे
हेतुभूत जपः इति अर्थः उच्यते इति बोधयति। एतावता इदं सर्वैः अवगतं वा? कश्चन संशयः अस्ति वा अत्र? अवगतवन्तो वा न वा? अन्यत् किमपि अस्ति वा इति पश्यामि। अन्तरान्तरेण युक्ते द्वितीया, कर्मप्रवचनीययुक्ते द्वितीया। अतः अनुर्लक्षणे इति सूत्रे हेतु इति शब्दः न प्रयुक्तश्चेदपि लक्षणे इति पदस्य व्याख्याने हेतुत्वार्थप्रतिपादकः नाम हेतुत्वं लक्षणम् इति उभयमपि तत्र अर्थत्वेन स्वीक्रियते इति एतावता एतस्य सूत्रस्य व्याख्या समाप्ता। इति संशयाः सन्ति वा अत्र? अवगतम् कार्यनियतपूर्वं वृत्तित्वं जपः विशाखानक्षत्रं न किल? अय्यो, विशाखानक्षत्रं न, शाखाग्रे नाम वृक्षस्य अवयवः शाखा इति। एतावत् सर्वैः अवगतं खलु? अग्रे पश्यन्तु। तृतीयार्थे अस्मिन् द्योते अनुः उक्तसंज्ञः स्यात्। अस्मिन् द्योते नाम तृतीयार्थे द्योते अनु इत्यस्य कर्मप्रवचनीयसंज्ञा भवति। उदाहरणं नदीम् अन्ववसिता सेना नद्या सह सम्बद्धा इत्यर्थः शीबन्धने क्तः। तृतीया विभक्तिः येषु अर्थेषु विहिता तस्मिन्नर्थे विद्यमानश्चेत् अनु इति तस्य सः अर्थः अनुना द्योत्यते चेत् तत्र अनु इत्यस्य कर्मप्रवचनीयसंज्ञा भवति। उदाहरणं नदीम् अन्ववसिता सेना इति उदाहरणं। नद्या सह सम्बद्धा, अत्र सहार्थे या तृतीया विधीयते सा तृतीया अत्र स्वीकृता। अस्मिन् सूत्रे तृतीयार्थ इत्यनेन सहार्थे या तृतीया सा स्वीक्रियते। तत्र हेतुः कः इति वयम् अत्र पश्यामः। तृतीयार्थे अनुः इति अनुवर्तते कर्मप्रवचनीयाः इत्यधिकृतम् अस्मिन् द्योत्ये इति। सहयुक्ते प्रधाने इति तृतीया। तृतीयार्थे द्योत्ये इति उक्तं खलु? तृतीयार्थः कः? सहयुक्ते प्रधाने इति तृतीया। साहित्ये द्योत्ये, साहित्यं नाम सहभावः, तस्मिन् अर्थे द्योत्ये अत्र अनु इत्यस्य कर्मप्रवचनीयसंज्ञा। अत्र तृतीयार्थे इत्यनेन कर्तृकरणे इति न गृह्यते। रामेण शरेणानुहतो बाली इत्यत्र उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति न्यायेन तृतीयायाः एव प्रवृत्त्या अस्याः संज्ञायाः फलाभावात् नापि एनाङ्गविकारः इति तृतीयार्थः अत्र विवक्षितः अनन्तरस्य इति न्यायेन कर्मप्रवचनीययुक्ते द्वितीया इत्यस्य सहयुक्ते प्रधाने इत्यस्यैव बाधकत्वात्। तदाह किं वदति? तृतीयार्थे अनु इत्यस्य कर्मप्रवचनीयसंज्ञा इति खलु वदति। तृतीया विभक्तिः बहुषु अर्थेषु विहिता। कथं तर्हि साहित्ये द्योत्ये एव अनु इत्यस्य कर्मप्रवचनीयत्वम् इति प्रश्नः। समाधानं वदति रामेण शरेण अनुहतः बाली, रामेण बाणेन हतो बाली इति वाक्यं प्रसिद्धमेव अस्ति खलु। तत्र रामेण बाणेन उभयत्रापि तृतीया वर्तते। एकत्र अनुक्ते कर्तरि तृतीया, अपरत्र अनुक्ते करणे तृतीया।
यदि अत्र उभयत्रापि अनुहतः हतः वाली इत्यत्र अनुप्रयोगः नास्ति अनुहता इति प्रयोगे तु अनु इति उपयुक्तम् अत्रापि अनुना तृतीयार्थः बोध्यते इति कृत्वा राम इति शब्दात् शर इति शब्दाद् वा तृतीयां बाधित्वा द्वितीया कुतो न तृतीयार्थे विद्यमानत्वात् अनु इत्यस्य कर्मप्रवचनीयत्वात् तद्योगे द्वितीया विभक्तिः कुतो न इति प्रश्नः समाधानं वदति अनु इत्यस्य तृतीयार्थे कर्मप्रवचनीयसंज्ञा कर्मप्रवचनीयसंज्ञा अस्ति चेत् कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिर्भवति रामेण शरेण उभयत्रापि या तृतीया सा कारके अर्थे विधीयमाना तृतीया अनुयोगे या तृतीया सा उपपदविभक्तिर्वर्तते यत्र एकस्मिन्नेव स्थले उपपदविभक्तिः कारकविभक्तिः उभयोः प्रसक्तिः तर्हि कारकविभक्तेः एव बलवत्वम् इति कश्चन सिद्धान्तः तमेव सिद्धान्तमत्र वदति उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति तेन किं भवति अनुयोगे या द्वितीया प्राप्ता तां बाधित्वा कारकविभक्तित्वात् तृतीयायाः एव बलवत्वम् अतः अनु इत्यस्य तृतीयार्थे कर्मप्रवचनीयसंज्ञा या उक्ता तत्रापि तृतीयार्थः करण इति वा कर्ता इति वा स्वीकारेण फलमेव नास्ति कुतः यत्र यत्र अनुयोगे द्वितीया प्राप्ता तृतीयार्थे सा तु उपपदविभक्तिर्भवति तत्रापि तृतीया यदि कारकतृतीयां स्वीकुर्वन्ति कारकतृतीयायाः बलवत्वात् सर्वत्रापि द्वितीयां बाधित्वा सा एव कारकतृतीया प्रवर्तते चेत् तस्मिन् तृतीयार्थे अनु इत्यस्य कर्मप्रवचनीयसंज्ञां विधाय प्रयोजनं न भवति इति कृत्वा अत्र अनु इति तृतीयार्थः नाम कारकतृतीया न स्वीक्रियते इति न्यायेन तृतीयायाः एव प्रवृत्त्या अस्याः संज्ञायाः फलाभावात् अनु इत्यस्य तृतीयार्थे कर्मप्रवचनीयसंज्ञाम् उक्त्वापि प्रयोजनं न पश्यामः अतः तत्र तृतीयार्थः नाम कारकतृतीया न स्वीक्रियते कारकतृतीया या वर्तते तस्मिन् अर्थे अनु इत्यस्य कर्मप्रवचनीयसंज्ञा न इति सिद्धम् अनन्तरम् इतोपि सन्ति खलु येनाङ्गविकारः इति सूत्रेणापि अङ्गविकारे अर्थे तृतीया विभक्ति विहिता अतः सः अर्थः अत्र कुतो न स्वीक्रियते इति चेत् वदति अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति अन्या परिभाषा वर्तते इयम् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा विधिः वा निषेधो वा अनन्तरं विद्यमानस्य भवति न तु व्यवधानेन विद्यमानस्य अतः कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रस्य अनन्तरं वर्तते इत्यस्य सहयुक्ते अप्रधाने इत्यस्यैव बाधकात् कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रं सहयुक्ते अप्रधाने इति सूत्रस्यैव बाधकं भवति न तु येनाङ्गविकारः इति सूत्रस्य किमर्थम् येनाङ्गविकारः इति सूत्रेणापि तृतीया एव विधीयते सहयुक्ते अप्रधाने इति सूत्रेणापि तृतीया एव विधीयते उभयोर्मध्ये कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रं कस्य बाधकम् सहयुक्ते प्रधाने इति सूत्रस्यैव बाधकम् किमर्थं तत्र वयं संख्यां पश्यामः कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रं द्वितीयाध्याये तृतीये पादे अष्टमं सूत्रमस्ति 2 3 8 सहयुक्ते प्रधाने इति सूत्रं द्वितीयाध्याये तृतीये पादे ऊनविंशति तदस्ति तस्य संख्या येनाङ्गविकारः द्वितीयाध्याये तृतीये पादे 20 वर्तते एतस्य सूत्रस्य संख्या किं सूत्रं येनाङ्गविकारः इति सूत्रं वर्तते 20 सूत्रस्य संख्या सहयुक्ते प्रधाने इति सूत्रस्य संख्या अस्ति 29
कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रस्य संख्या अस्ति 8. अतः 8मं सूत्रमिदं कस्य बाधकं भवति? 29 वर्तते यस्य सूत्रस्य संख्या सः युक्ते प्रधाने इति तस्यैव बाधकं न तु एनाङ्गविकारः इति सूत्रस्य। अवगतं वा? अतः अत्र तृतीयार्थे अनु इत्यस्य कर्मप्रवचनीयसंज्ञा नाम तृतीयार्थः कः स्वीक्रियते? सः युक्ते प्रधाने इति सूत्रेण विहिता या तृतीया स एव अर्थः अत्र स्वीक्रियते इति वदति। अनन्तरं नद्या सह सम्बद्धा इत्यारभ्य वयं पुनः श्वः पठिष्यामः।